संप्राप्तो मथुरां दिनार्ध विगमे तत्रांतरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहलस्त्री पुंसोद्यतगण्यपुण्यनिगलैः आकृष्यमाणो नु किम् त्वत्पादद्युतिवत्सरागसुभगाः त्वत्मूर्तिवत्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिता कचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृथाः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनाम् मालाभिस्तबकैस्तवैरपि पुनः मालाकृता मानितो भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनः दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददाः तस्या महान्तं हृदि चित्तस्थां ऋजुतां मथ प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीम् तावत् निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चिद्दते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्टम्बतः यतोऽद्य विपुलामार्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन्नालेपदात्र्यातया दूरात्कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वतागममहाहर्षोल्लद्देवकी वक्षोजप्रगलत्पयोरसमिषा त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येणनुतेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुः मामेति वादात्पुरः प्राघृण्णा समरोपय किल समाक्राक्षीरभाङ्क्षीरपि शक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहतरक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात्वातेश संरक्ष माम् श्रीकृष्णशरणं मम गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।